सोमवार से शुक्रवार रात 10 बजे सिर्फ डीडी न्यूज पर। झूठ से भी खतरनाक होता है अधूरा सच, और वैसे ही खतरनाक होती है अधूरी खबर, क्योंकि हर खबर के साथ जुड़ा होता है उसका इतिहास, वर्तमान और भविष्य। देखिए हर बड़ी खबर जिसमें होगा तथ्य, तर्क और सबूत। देखिए पूरा सच। अभिवादये अहमस्मि नारायण दत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। पाकिस्तानदेशस्य मिथ्यात्वं सर्वसमक्षम् उपस्थापयितुं सज्जं प्रतिनिधिमण्डलम् अद्य प्रभृते विदेशयात्रायां। श्रीकान्तसिन्धे इत्येतस्य नेतृत्वयुतः समूहः संयुक्त अरब अमीरात, कांगो, लाइबेरिया इत्येतेषु देशेषु उपस्थापयिष्यति भारतस्य विचारविशेषम्। वक्फ इत्याख्यं विधिम् आश्रित्य अद्य पुनः शीर्षन्यायालये वादश्रवणम्। न्यायाधीशः प्रतिपादितवान् मध्यवर्तिमुक्त्यर्थं सुदृढं भवेत् प्रकरणम्। अद्य केन्द्रप्रशासनस्य पक्षं शृणुयात् तावत् शीर्षन्यायालयः। प्रवासिनां निर्वासनम् आलक्ष्य पुनरपि आबद्धः संयुक्तराज्य अमेरिकादेशस्य राष्ट्रपतिः। तत्रत्यः संघीयन्यायालयः कथितवान् प्रवासिनः दक्षिण सूडान देशं सम्प्रेष्य ट्रम्प इति प्रशासनेन न्यायालयीयादेशस्य कृतम् उल्लङ्घनम् इति। ISSF जूनियर वर्ल्ड कप इत्याख्य प्रतियोगितायाम् एड्रियन कर्माकरः रजतपदकं प्राप्तवान्। 50 मीटर मितायां राइफल प्रोन इत्याख्यायां स्पर्धायां प्रथम विश्व चषक प्रतियोगितायां कृतवान् असौ अद्भुतं प्रदर्शनम्। अपि च मुम्बई कोङ्कण क्षेत्रयोः आगामि 4 दिनानि यावत् अतिवृष्टेः तीव्रतर वायोः च सञ्चेतना। तावत् असमराज्ये अपि वृष्टिपरा सञ्चेतना प्रसारितं गता। अथ उत्तरभारतं साम्प्रतमपि भीषणोष्णतायाः मुक्तिं प्रतीक्षते। साम्प्रतं वार्ताः विस्तृतीकृताः। शिवसेनादलस्य सांसदस्य श्रीकान्त शिन्दे इत्येतस्य नेतृत्वे एकं दलम् अद्य संयुक्तारबामीरातदेशं गच्छति। एतद्दलं मे मासस्य 24 दिनाङ्के कांगो इत्यत्र, अथ मे मासस्य 28 दिनाङ्के सियेरा लियोन इत्येतस्य देशस्य यात्रां करिष्यति। अन्ते तावत् दलमेतत् मे मासस्य अन्तिमे दिनाङ्के लाइबेरिया देशं सम्प्राप्स्यति। अवधेयास्पदमस्ति यत् पहलगाम क्षेत्रे सञ्जातस्य आतङ्क्याक्रमणस्य अनन्तरम् आतङ्कवादविरुद्धम् ऑपरेशन सिन्दूर इत्याख्यं विशेषाभियानं प्रवर्तितमासीत्। एतदेव विशेषाभियानम् अथ पाकिस्तानदेशस्य सम्बद्धं मिथ्यात्वं सर्वसमक्षम् उपस्थापयितुं 7 सर्वदलीयं शिष्टमण्डलानि तावत् सर्वदलीयानि संघटितानि सन्ति। एतस्मिन् क्रमे भारतस्य राजनयपरक वैश्विकसम्पर्काय निश्चितस्य शिष्टमण्डलस्य प्रथमं शिष्टमण्डलम् अद्य 4 देशेषु गच्छति। वक्फ इत्याख्यं विधिमाश्रित्य अद्य पुनः शीर्षन्यायालये वादश्रवणं भवेत्। तत्र तावत् न्यायाधीशः प्रतिपादितवान् यत् मध्यवर्तिमुक्त्यर्थं सुदृढं भवेत् वस्तुतः सम्बद्धमेतत् प्रकरणम्। अद्य तावत् पुनरपि केन्द्रप्रशासनस्य पक्षं शीर्षन्यायालयः विशेषतः शृणुयात्। अमृत भारत रेल स्थात्र योजनायाः अन्तर्गतं देशे 3 रेल स्थात्राणाम् उद्घाटनं समाचरिष्यते। प्रधानमन्त्री नरेन्द्र मोदी श्वः दृश्यश्रव्यप्रणालिकया एतेषां रेल स्थात्राणाम् उद्घाटनं करिष्यति। रेल स्थात्राणां विकासक्रमे महाराष्ट्रस्य कल्याणे स्थितस्य शहाड इत्याख्यस्य रेल स्थात्रस्य पुनर्विकासः जनध्यानम् आकृष्टं करोति। अत्र रेलस्थात्रतः प्रतिदिनं 30,000 यात्रिणः गमनागमनं कुर्वन्ति इति धिया शहाड रेलस्थात्रं पूर्णतः आधुनिकसुविधासंवलितं विकसितं च कृतम् अस्ति। शहाड स्टेशन जो है वो अमृत भारत योजना के अंतर्गत काम कर रही है
जिसमें कि स्टेशन पर पैसेंजर को ज़्यादा से ज़्यादा सुविधा देने की कोशिश की गई है। जैसे कि स्टेशन के तीनों साइड में पार्किंग सुविधा की गई है। अभी ये योजना के अंतर्गत जो टॉयलेट बनाई गई है वो काफ़ी अच्छी टॉयलेट बनाई गई है, जिसमें स्नान गृह भी बनाया गया है, जो कि नॉर्थ साइड की फर्स्ट सुविधा है। यहाँ पर जो दिव्यांग प्रवासियों के लिए अलग से विंडो की सुविधा की गई है, जो कि आज के मॉडर्न तरीके से बनाई गई है। विश्व स्वास्थ्य सभायाः 870तमे सत्रे प्रधानमन्त्री नरेन्द्र मोदी स्वास्थ्य कल्याण महत्त्वमालक्ष्य स्वीय विचारविशेषं प्रकाशितवान्। असौ उक्तवान् यत् ऐषमः विश्व स्वास्थ्य सभायाः विषयः अस्ति स्वास्थ्यार्थम् एकं विश्वं, यद्धि भारतस्य वैश्विक स्वास्थ्य दृष्टिकोणं प्रकाशयति, एकतां समग्र कल्याण भावनां च दर्शयति। प्रधानमन्त्री समावेशि सहयोग संवर्धनाय बलं प्रदत्तवान्। सहैव असौ प्रविधेः प्रयोगपुरस्सरं भारतसन्निभेषु जनसंख्या संवलितेषु देशेषु सारल्येन स्वास्थ्यसेवाः प्रभावितया प्रापयितुं सविशेषं विनिवेदितवान्। With telemedicine, nobody is too far from a doctor. Our free telemedicine service has enabled over 340 million consultations. Friends, due to our initiatives, there has been a heartening development. The out-of-pocket expenditure as percentage of total health expenditure has fallen significantly. At the same time, government health expenditure has gone up considerably. केन्द्रीय गृह सहकारिता मंत्री अमित शाहः गतदिने नवदिल्ल्याम् ओवर्सीज सिटिजन ऑफ इंडिया इत्येतद् अर्थात् देशात् बहिर्वर्तिनः नागरिकान् आलक्ष्य नवं वेबफलकं प्रारब्धवान्। गते वर्षदशके सञ्जातां महत्त्वपूर्ण प्राविधिक प्रगतिम् अथ ओवर्सीज सिटिजन ऑफ इंडिया इत्येतस्य पत्रधारकेभ्यः प्राप्तां प्रतिक्रियां निध्याय प्रवर्तमानत्रुटीनां न्यूनीकरणाय उपयोक्तॄणाम् अनुभवसमीकरणाय च एतत् नवं OCI इत्याख्यं वेबफलकं विकसितमस्ति इति अवधातव्यम्। ब्राजीलदेशे ब्रिक्स परिवहनमन्त्रिणां समूहेन जगति जीवाश्मेन्धनप्रदूषणस्य न्यूनीकरणाय ऐतिहासिकः निर्णयः गृहीतः। उपवेशने भारतस्य प्रातिनिध्यं कृतवान् केन्द्रीय परिवहन राजमार्गमन्त्री नितिन गडकरी इत्येषः उक्तवान् यत् प्रधानमन्त्रिणः नरेन्द्रमोदिनः भविष्यगतदृष्ट्यनुसारेण नवदिल्ली निश्चयेन 70-2000 यावत् कार्बन् इत्यस्य अधिकोत्सर्जनक्रमे ताटस्थ्यम् आचरितुं प्रयतेत इति। शिक्षामन्त्री धर्मेन्द्र प्रधानः देशस्य शिक्षाविदः प्रार्थितवान् यत् ते तस्मादेव शैक्षणिकसत्रात् कृत्रिमबुद्धिमत्तारूपं विषयम् औपचारिकशिक्षात्वेन स्वीकृत्य विद्यालयीयपाठ्यक्रमे समावेष्टुं प्रयासं कुर्युः इति। अचिरादेव नवदिल्ल्यां कार्यक्रममेकं सम्बोधयन् असौ निरूपितवान् यत् अस्माभिः बालानाम् आयुः निध्याय कृत्रिमबुद्धिमत्ताधृतानां पाठ्यपुस्तकानां निर्माणं करणीयम् इति। अत्र तेन सहैव उक्तं यत् चन्द्रयान, आकाश, ब्रह्मोस् इत्येतेषां सफलताः तावत् उन्नतायाः दृढायाः च अस्मदीयशिक्षाव्यवस्थायाः प्रमाणभूताः अथ अत्र इतोपि शोधदृष्ट्यर्थं प्रयतनीयम्। AI को आने वाले इसी सत्र में मॉड्यूल की फॉर्म पे नई किताब बना रहे हैं NCERT, चैप्टर की फॉर्म पे, फॉर्मल एजुकेशन में, इंफॉर्मेटिव एजुकेटिव फॉर्म पे। मैं इसी साल भारत की स्कूली बच्चों को AI शिक्षा के साथ जोड़ने की आपको आह्वान करता हूं। उसके उपाय निकालिए। हम दुनिया की स्पर्धा में भारत के बच्चों को पीछे नहीं रख सकते हैं। इसी शिक्षा वर्ष में एज अप्रोप्रिएट AI एम्बेडमेंट ऑफ एजुकेशन टेक्स्ट बुक करना ही पड़ेगा। नवदिल्ली स्थिते श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालये प्रवर्तमान मासस्य 29 दिनाङ्के एकदिवसीया राष्ट्रीय विशिष्टा संगोष्ठी समायोजिता। विकसित भारत 2047 इत्येतेन अथ राष्ट्रं सर्वोपरि इत्येतेन च अभियानेन सम्बद्धे आयोजने तस्मिन् धर्मचक्रवर्ती ज्ञानपीठ पद्मविभूषणादि पुरस्कारैः समलङ्कृतः जगद्गुरुः श्रीरामभद्राचार्यः मुख्यातिथित्वेन उपस्थितः अभवत्। संगोष्ठ्याः समारम्भः वेदमन्त्रोच्चारपुरस्सरं सञ्जातः। कार्यक्रमं सम्बोधयन् जगद्गुरुः श्रीरामभद्राचार्यः प्रतिपादितवान् यत् संस्कृतानां संस्काराणां हि भाषा संस्कृतभाषा। एतया भाषया जनाः संस्कारसम्पन्नाः भवन्ति इति।
संस्कृतानां संस्काराणां भाषा संस्कृत भाषा प्रथमम्, पुनः संस्कृतानां संस्कारवतां भाषा संस्कृत भाषा द्वितीय, पुनः संस्कृता चासक भाषा संस्कृत भाषा संस्कारवती भाषा इति तृतीयम्। संस्क्रियन्ते भूष्यन्ते अलङ्क्रियन्ते जनाः यया सा संस्कृत भाषा, सा संस्कृता सा चासक भाषा संस्कृत भाषा। अनया भाषया जनाः संस्कार संपन्ना क्रियन्ते। अहम् एतत् संस्कार संबंधे वाल्मीकि रामायणस्योद्धरणं प्रस्तोतुं समीहे मुधा परीक्षा ही तकलीफदासा पाश्चात्य वर्गैकृत भूरिहासा विशीर्ण भाषा विलसन निराशा साम्रोड मारोदिति देव भाषाया समुन्नते अस्माभिः सर्वदा जतनीयम्। तावत् जगद्गुरुः श्रीरामभद्राचार्यः अत्र उक्तवान् यत् एतया संस्कृतया भाषया वस्तुतः जनाः एकीक्रियन्ते। वयं राष्ट्रियैकताम् इच्छामः चेत् संस्कृतभाषायाः संवर्धनम् अत्यन्तमेव आवश्यकम्। वेदमारभ्य साम्प्रतं यावत् संस्कृतेन एव संस्काराः प्राप्यन्ते, एतेनैव च आचाराः अपि संवर्धन्ते इति। यदि राष्ट्रं विरक्षितवो वयं तर्हि संस्कृत भाषामपि शिक्षितुं यत्नं कुर्याम इति मदीयः वर्तते। कश्चन निराग्रहः आग्रहः अनेन भाषया जनाः समवायसुरागमि सति अनेन भाषया जनाः एकीक्रियन्ते। अस्माकं संस्कृत भाषा या सर्वत्र विश्वे एकैव वर्तते। अतएव यदि एतस्य राष्ट्रस्य समवायं वयम् इच्छामः तदा संस्कृत भाषां वयं शिक्षेमहि। संस्कृत भाषां शिक्षेमहि और संस्कृत भाषां दीक्षेमहि च। अत्रत्ये कार्यक्रमे अध्यक्षत्वेन श्रीलाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयस्य कुलपतिः प्रोफेसर मुरली मनोहर पाठकः, सारस्वतातिथि तुलसीपीठस्य उत्तराधिकारी च आचार्यः श्रीरामचन्द्रदासः अथ शताधिकाः विद्वांसः शोधार्थिनः छात्राः अपि उपस्थिताः आसन्। इंडियन प्रीमियर लीग इत्याख्यायां प्रथितायां क्रिकेट प्रतियोगितायां ह्यः राजस्थान रॉयल्स चेन्नई सुपर किंग्स इत्येतयोः दलयोः मिथः संघट्टः अभवत्, यत्र राजस्थान रॉयल्स इत्येतत् दलं चेन्नई सुपर किंग्स इत्येतत् दलं सप्रभुत्वं षट्स्तोभरक्षापुरस्सरं पराजितवत्। तत्र स्पर्धाक्रीडकरूपं सम्मानम् आकाशमध्वाल इत्यसौ अर्जितवान्। ध्यातव्यमस्ति यत् अद्य मुम्बै इंडियन्स डेल्ही कैपिटल्स इत्येतयोः दलयोः मध्ये विशेषः रोमाञ्चकः च संघट्टः भवेत्, यतः अद्य यदपि दलं स्पर्धामेतां विजयेत तद् अन्तिमचतुर्दलेषु स्वकं प्रवेशं सुनिश्चिनुयात्। गुजरात टाइटन्स, रॉयल चैलेंजर्स बेंगलुरु, पंजाब किंग्स इत्येतानि त्रीणि दलानि पूर्वत्रैव अत्र स्वस्वस्थानं प्राप्नुवन्। इतः पूर्वं हि सनराइजर्स हैदराबाद इत्येतेन दलेन लखनऊ सुपर जायंट्स इत्येतत् दलम् अन्तिमचतुर्दलेषु साम्प्रतं न कथमपि प्रवेष्टुमर्हम् इति सुनिश्चायितवत्। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।